रूपापि विघ्नात्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या विधीन्द्राधिमृग्या गणेशाभिधामे विदत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्दं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदिद्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं भजे लोकपालं महादेवबालम्। यदा सन्निधानं गता मानवामि भवाम्बोधिभारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे य आस्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्दे सरङ्गालयं यान्ति तुङ्गः तथैव पदः सन्निधिं सेव्यमाने इति वोर्मिपङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम्। गिरौ मन्निवासेन रायेतिरूढाः तथा पर्वते राजते तेतिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाबोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासारसन्तं शनार्तिं हरन्तं शयामो गुहं तम्। रसस्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्चन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। प्रणद्धं सखे मञ्जुलेत्यन्तशोने मनोहारि लावण्यपीयूषपूर्णे मनःषत्पदे मे भव क्लेशतप्तः सदा मोदतां स्पन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भाषमानं वनत्किङ्किणी मे कलाशोभमानं रसद्येमपट्टेन विद्योतमानं कटिं भावये स्कन्दते दीप्यमानम्। कुलिन्देशकन्या गणाम्बोगतुङ्गस्तनालिङ्गनाशक्तकाश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम्। विधौ क्लिप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते वशुण्डान् द्विषत्कालदण्डान् अतीन्द्रादिचण्डान् जगत्रानशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदा शङ्घृकाङ्कायतिस्सुः समुद्यन्त एव स्थिता श्वेत्समन्तात् सदा पूर्णबिम्बाकलङ्कैशहीन सदा त्वन्मुखानां ध्रुवे स्कन्दसाम्यम्। स्फुरन्मन्दहासै सहंसानि सञ्चत् कटाक्षावले भृङ्गसङ्गोज्ज्वलानि सुधास्यन्ति बिम्बाधरानीश सूनु तवालोकये षण्मुखाम्भोरुहानि। विशालेषु कर्णातदीर्घेष्वजस्रं तया सिन्धुषु द्वादशस्वीक्षणेषु मयीषत्कटाक्षः सकृत्पातितश्चेत् भवेते दयाशीलकानामहानिः। सुतीक्ष्णो भवो मेऽसि जीवेति शब्दः सपन्मन्त्रमीशो मुदा जिग्रतेयान् जगद्भारभृत्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः।
स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसद्घण्टभागः कटौ पीठवासाकरे चारुशक्तिः पुरस्तान्ममास्तां पुरारे सनूजः इहायाहि वत्सेति हस्तान् प्रसार्य वयत्याधराचङ्करे मातुरङ्गात् समुत्पत्य तातं शयन्तं कुमारम् हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारेषु सूनो गुहस्कन्दसेनापते शक्तिपाणि मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तातिहारे प्रभोतारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसंज्ञे विचेष्टे कपोद्धारि भक्ते भयोत्कम्पिगात्रे प्रयाणोन्मुखे मय्यनादे तदानीं धृतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपतः चिन्तिबिन्दीति मां दर्शयत्सु मयूरं समारुह्य माभीरिति त्वं पुरशक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं शमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्रान्तभुक्त्वा त्वया शूरनाम हतस्तारकासंहवग्रस्य दैत्यः ममातर्हृदिष्टं मनः क्लेशमेहं नहं प्रभो किं करोमि त्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याञ्चे भवद्भक्तिरूढं सदा क्लिप्तबाधम् अमाद्यं धृतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयाशप्रमेह स्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवद्भद्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तश्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदानि गुहादैवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गप्रशूर्वा नरो वात नारी गृहे ये मदीयाः यजन्तो नमस्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगापक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नासु दूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल चैत्रेऽपि चाच स्वपुत्रापराधं सहेतेन किं देवसेनादिनाथः अहं चाति बालो भवान् लोकनाथः क्षमस्वापराधं समस्तं महेश नमः शक्तये चाभितुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जयापारधामन् जयामोहकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेषु सूनो भुजङ्गाख्यवृत्तेन क्लिप्तं समं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य
सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्तेन रसः लभेत् स्कन्दसायुज्यमन्तेन रसः।